नमो नमः सर्वेभ्यो भवद्भ्यः श्रोतृभ्यः मित्रेभ्यः। सिद्धांत कौमुद्याः तिङन्त प्रकरणान्तर्गते अदादि प्रकरण पाठे अद्य 8,चत्वारिंशदधिक-200तमः पाठः प्रारभ्यते। विगते पाठे इङ् अध्ययने इति धातोः अवशिष्टयोः लकारयोः लुङ् लृङ् लकारयोः रूपाणि सर्वाणि निगदितानि। ततः अग्रे अद्य इक् स्मरणे इति धातुम् आरभ्य रूपाणि उच्यन्ते। पूर्वं धातुः आसीत् इण् गतौ, ततः इङ् अध्ययने इदानीं वर्तते इक् स्मरणे। एते त्रयः अपि इकाररूपाः एव धातवः सन्ति। इङ्त्वात् आत्मनेपदी अस्ति, इण् परस्मैपदी, इक् परस्मैपदी अस्ति। अयमपि अधिपूर्वः। यथा इङ् अध्ययने स नित्यम् अधिपूर्वः, तथैव इक् स्मरणे अयमपि नित्यम् एव अधिपूर्वः। इङ् अध्ययने इत्यस्य तु पाठे एव धातुपाठे एव उक्तमस्ति, किन्तु इक् स्मरणे अस्य धातुपाठे तु धातोरस्य इक् अधिपूर्वकत्वम् अनुक्तम्। अतः कथं वक्तुं शक्यते यत् इक् स्मरणे इति धातुरपि नित्यम् अधिपूर्वः प्रयोक्तुं शक्यः इति। तत्र प्रमाणं किमस्ति अस्य नित्यम् अधिपूर्वकत्वे इति प्रश्ने उच्यते अधिगर्थदयेषाम् इति लिङ्गात्। लिङ्गं ज्ञापकम्। अत्र ज्ञापकम् अस्ति कुत्र? इक् स्मरणे इति धातोः नित्यम् अधिपूर्वकप्रयोगे किमस्ति ज्ञापकम्? अधिगर्थदयेषां कर्मणि इति सूत्रम्। स्मर्यते सूत्रम्? किं भवति सूत्रेण अनेन? अधिगर्थदयेषां कर्मणि एतेन सूत्रेण किं भवति? कस्मिन् प्रकरणे आगतम्? कारकप्रकरणे। शेषे षष्ठी भवति, कर्मणि अपि षष्ठी भवति शेषत्वविवक्षायाम्। यद्यपि षष्ठी शेषे इति सूत्रेणैव शेषे षष्ठी सिद्धैव, पुनः किम् अनेन प्रकरणान्तर्गतेन सूत्रेण पुनः विशिष्य षष्ठी विधानं? किमर्थं? समासुवारणार्थं। प्रतिपद विधाना षष्ठी न समस्यते इति समास निषेधार्थं। प्रतिपद विधाना या षष्ठी तस्याः षष्ठ्याः षष्ठी समासो न भवति। मातुः स्मरणम्। अत्र अधिगर्थः धातुः अस्ति। कः? स्मृ धातुः। सूत्रस्य अर्थः कः? अधिगर्थः दयः, अधिगर्थश्च दयश्च ईशश्च इति अधिगर्थदयेषाः। तेषाम् अधिगर्थदयेषाम्। अधिगर्थ शब्देन कः अर्थः भवति? अधिपूर्वकः यः इक् धातुः तस्य यः अर्थः कः अर्थः स्मरणं स एव अर्थो भवति
यस्य धातोः सः धातुः अधिगर्थः। अधिपूर्वकः इक् अधिक अधिकः अर्थः इव अर्थो यस्य स अधिगर्थः ततस्य अधिगर्थस्य धातोः कर्मणि शेषे षष्ठी भवति। अत्र विचारयन्तु सूत्रकृता अधिगर्थ शब्द प्रयोगः किमर्थं कृतः? यदि अयं धातुः नित्यम् अधिपूर्वकः स्मरणे अर्थे न प्रयुज्येत अपितु अधि इति उपसर्गं विनापि यदि अस्य प्रयोगः स्यात् तदा सूत्रकृता तत्र किं वक्तव्यं स्यात्? इगर्थदयेषां कर्मणि। तत्र अधि इति उपसर्गस्य प्रयोगः नावश्यकः, किन्तु कृतः सूत्रकारेण अधिविशिष्टस्य इकः प्रयोगः तेन ज्ञायते। किं ज्ञायते? स्मरणे अर्थे अयम् इक धातुः नित्यम् अधिपूर्वकः एव प्रयुज्यते। ज्ञापकं दत्तम् अधिगर्थदयेषाम् इति लिङ्गात् अन्यथा हि इगर्थेत्येव ब्रूयात्। कः? सूत्रकारः। सूत्रे अधिगर्थदयेषां कर्मणि इत्यत्र अधि इति उपसर्गस्य प्रयोगम् अकृत्वा किं सूत्रं कुर्यात्? इगर्थदयेषां कर्मणि। तत्र अधिपूर्वकस्य इकः प्रयोगः सूत्रकारकृतः ज्ञापको भवति यत् स्मरणार्थकः यः इक धातुः सः अधिपूर्वकः एव नित्यं प्रयुज्यते। भवतु। अग्रे वार्तिकम् अस्ति इणबदिक इति वक्तव्यम्। इणबत् इकः इति वक्तव्यं वाच्यं। कः अर्थः? इणः तुल्यम् इणवत्। कस्य? इकः। इकः धातोः अपि इणवत् कार्यं भवति, अर्थात् यत् कार्यम् इणः भवति तत् कार्यम् इकः अपि धातोः भवति। इक धातौ इणबद् भावः अतिदिश्यते। इणबद् भावेन किं भवति? इण धातोः यद् यत् कार्यं भवति तत् कार्यम् इक् धातोरपि भवति। किं भवति कार्यम् इण धातोः? इणो यण्। अनेन सूत्रेण इयङादेशं बाधित्वा अजादौ प्रत्यये परतः यणादेशो भवति। यन्ति इ अन्ति। अन्ति इति अजादौ प्रत्यये परे इ धातोः अचिष्णुत् धातु भ्रुवं योर्यङुमगौ इति सूत्रेण प्राप्तम् इयङादेशं बाधित्वा इणो यण् इति सूत्रेण यणादेशो भवति। त इणबद् भावाति देशेन स यणादेशः अस्यापि इक् धातोरपि भवति। एवमेव अन्यत् कार्यमस्ति इणो गा लुङि। लुङि लकारे इण धातोः गादेशो भवति। त इणबद् भावेन स गादेशः इक् धातोरपि भवति। अतः तदनुरूपमेव प्रयोगः अपि दर्शितः अधियन्ति अध्यगात्। अधियन्ति इत्यत्र इणोयण् इति सूत्रेण यणादेशः, अध्यगात् इत्यत्र इणबद् भावेन इणो गालुङि इति सूत्रेण इकः स्थाने अपि गादेशः। लुङिलकारे रूपम् अध्यगात्। इदानीं रूपाणि वक्तव्यानि। लटिलकारे अधिपूर्वकः प्रयोगः कर्तव्यः। रूपाणि तु यथा इण धातोः भवन्ति तथैव इक् धातोः अपि भवन्ति। प्रथमपुरुष बहुवचने इणबदेव यणादेशो भवति। अतः तादृशानि एव रूपाणि भवन्ति। केवलम् अस्य प्रयोगः अधिपूर्वकः कर्तव्यः। तस्य अधिं विनापि भवति, अस्य
अधिसहितस्यैव भवति। अतः अधिपूर्वकस्य प्रयोगाः वक्तव्याः। अध्येति, अधीतः, अधीयन्ति, अध्येषि, अधीथः, अधीथ, अध्येमि, अधीवः, अधीमः। एवमेव लिटि अपि याय, इयतुः, इयुः इत्यादीनि रूपाणि भवन्ति। तत्र अधि इति उपसर्गं योजयित्वा प्रयोगः कर्तव्यः। अधीयाय, अधीयतुः, अधीयुः। मध्यम पुरुषैकवचने खलि रूपद्वयं भवति। भारद्वाज नियमेन इडागम विकल्पेन इडागम पक्षे रूपं भवति इयैथ, इडागम भावे इयेथ। तत्र अधि इति उपसर्गयोगे अधीयैथ, अधीयेथ इति रूपद्वयम्। एवं द्विवचने अधीयतुः, बहुवचने अधीय, उत्तम पुरुषे अधीयाय, अधीयय, अधीव, अधीम। लुङि अधि इति उपसर्ग योगे अध्येता, अध्येतारौ, अध्येतारः, अध्येतासि, अध्येतास्थः, अध्येतास्थ, अध्येतास्मि, अध्येतास्वः, अध्येतास्मः। लिङि लृटि, लृटि अध्येष्यति, अध्येष्यतः, अध्येष्यन्ति, अध्येष्यसि, अध्येष्यथः, अध्येष्यथः, अध्येष्यामि, अध्येष्यावः, अध्येष्यामः। लोटि लट्वत् कार्यं कृत्वा लोट् प्रयुक्तानि कार्याणि कर्तव्यानि। अध्येतु, अधीतात्, तातङ् पक्षे, तातङ् पक्षे गुणाभावः। अध्येतु, अधीतात्, अधीताम्, अधीयन्तु, अधीः, अधीतात्, अधीतम्, अधीत। उत्तम पुरुषे आडागमे गुणे अयानि, अयाव, अयाम इति रूपं भवति। तत्र अधि इति उपसर्ग योगे अध्ययानि, अध्ययाव, अध्ययाम इति रूपाणि। लङि ऐत्, ऐताम्, आयन् इत्यादीनि रूपाणि भवन्ति। अस्य अधि इति उपसर्ग योगे अध्यैत्, अध्यैताम्, अध्यायन्, अध्यैः, अध्यैतम्, अध्यैत, अध्यायम्, अध्यैव, अध्यैम इति रूपं भवति। तत्र अध्यायन् इति प्रयोग विषये किंच लटि, लोटि अपि यन्ति, यन्तु इति प्रयोग विषये मतान्तरम् अपि उच्यते। किमस्ति मतान्तरम्? उच्यते केचित्तु आर्धधातुकाधिकारोक्तस्यैव अतिदेशम् आहुः। केचन व्याख्याकाराः एवं व्याचक्षते यत् इण्बदिक इति वक्तव्यम् इति यद् वार्तिकं तद् वार्तिकं क्वास्ति? इणो गा लुङि इति सूत्रे वर्तते। तत् सूत्रं वर्तते आर्धातुके इत्यधिकारे। अतः इणबदिकः इति वक्तव्यम् इति वार्तिकम् एतेन वार्तिकेन इणवत्वाति देशः कुत्र भवति, कस्मिन् कार्ये भवति? यत् कार्यम् आर्धधातुकाधिकारोक्तं भवति। यथा इणो गा लुङि इति कार्यं, गादेशः आर्धधातुकाधिकारोक्तः, तत्र भवति इण्वद्भावः, अन्यत्र न भवति। यत् कार्यम् आर्धधातुकाधिकारोक्तं नास्ति तत्र न भवति, तेन इणो यण्। इदं तु आर्धधातुकाधिकारोक्तं नास्ति, अत्र यणि कर्तव्ये इण्वद्भावो न भवति। तेन इणो यण् इति यणादेशः लटि, लोटि, लङि न प्रवर्तते।
तर्हि किं रूपं भवति अस्य इक् धातोः प्रथम पुरुष बहुवचने लटि यन्ति इत्यस्य स्थाने किं रूपं भविष्यति? यदा इणो यण् इति सूत्रेण इकारस्य यण् भवति यङं बाधित्वा तदा भवति यन्ति। यदा अतिदेशो न भविष्यति तदा यण् न भविष्यति। यण् भावे किं भविष्यति? इयङादेशः। इयङि कृते किं रूपं भविष्यति? इयन्ति। इय अन्ति सम्मेलने इयन्ति। एवमेव लोटि इयन्तु। लङि इयन् आडागमे आटस्थ इति वृद्धौ अय्यन् अय्यन्। यङि कृते इयन् इति रूपम् आडागमे आटस्थ इति वृद्धौ अय्यन्। त्रिष्वपि लकारेषु रूपभेदः जातः मतान्तरे। ग्रंथकृन् मते तो सार्वत्रिकः अतिदेशः, परंतु अन्य व्याख्या कृन् मते केवलम् आर्धधातुकाधिकारोक्त कार्ये कर्तव्ये एव इण्वद् भावातिदेशः। तेन यणि कार्ये न भवति। अत्र किमपि प्रमाणम् अपि देयम्। प्रमाणरूपेण दीयते किं? तन्मते यण् न तथा च भट्टिः। भट्टिकाव्यस्य उदाहरणं दीयते प्रमाणरूपेण। महाकवेः भट्टेः वर्तते भट्टिकाव्यं। तस्य भट्टिकाव्यस्य प्रयोगः प्रमाणरूपेण दीयते। कः प्रयोगः? ससीतयोराघवयोरधीयन् इति। एकः चरणः अत्र दत्तः अस्ति श्लोकस्य। सम्पूर्णः श्लोकः स्मरणीयः भट्टिकाव्यस्य। सूतोऽपि गंगा सलिलैः पवित्वा। सूतोऽपि गंगा सलिलैः पवित्वा सहाश्वमात्मानमनल्पमन्युः। ससीतयोराघवयोरधीयन् श्वसन् कदुष्णं पुरमाविवेश। सीता सहितौ राम लक्ष्मणौ गंगां तीर्त्वा वनं गतवन्तौ। सूतः सारथी पुनः अयोध्यां नगरीं प्रति प्रत्यावर्तितः। किं कृत्वा? सूतोऽपि गंगा सलिलैः अश्वेन सह आत्मानम् अपि पावयित्वा पवित्वा। पुंग धातोः प्रयोगः वर्तते। पवित्वा इति प्रयोगः पुंग धातोः वर्तते। त्वा प्रत्यये पुंग धातुः उगन्तः अस्ति, उकारान्तः। उगन्तत्वात् सेट्कस्यापि धातोः किति प्रत्यये इडागम निषेधः प्राप्तः। केन भवति? उगन्त धातोः गिति किति प्रत्यये इडागम निषेधः केन सूत्रेण भवति? वदन्तु। श्रिकः किति। श्रियः एकाचः उगन्ताच्च परयोः गित्कितोः इण्। उगन्तो धातुः वर्तते पु धातुः, तस्मात् परः कित् प्रत्ययः अस्ति क्त्वा, तस्य इडागम निषेधः प्राप्तः। तं निषेधं बाधित्वा पूङश्च इति सूत्रेण इडागमो भवति। विकल्पेन इडागमे
सेट जातः अक्त्वा तस्य सेटः अक्त्वः कित्व निषेधः भवति पुंगः क्त्वा च इति सूत्रेण तेन धातोः गुणो भवति। क्त्वा प्रत्ययस्य कित्वेपि पुंगः क्त्वा च इति सूत्रेण कित्व निषेधात् धातुः गुणो भवति ऊकारस्य ओकारः तेन किं रूपं भवति पवित्वा। अश्वम् अपि गंगाजलेन सुनपनेन पवित्वा आत्मानम् अपि गंगाजलेन पवित्वा सः सूतः किं कृतवान् सीतयोराघवयोरधीयन् सीता सहितयोः राघवयोः रामलक्ष्मणयोः अधीयन् अधीयन् अर्थात स्मरण अयमेव अधिपूर्वकः इक धातुः वर्तते। तस्य लटि लकारे लटः स्थाने क्षत्रादेशे लटः क्षत्रिशानचाव प्रथमा समानाधिकरणे क्षत्रादेशे अनुबंधलोपे क्षतरि अत इति अवशिष्यते। इ अत शपि शपो लुकि अदादित्वात् अधिप्रवृत्तिभ्यः शपः इ अत इति अवशिष्टम्। अत्र अतिपरे इकारस्य धातोः इयङादेशः कृतः। इयङादेशे किं रूपम् इय अत सम्मेलने इयत् अधि इति उपसर्गयोगे अधि इयत् सवर्ण दीर्घे अधीयत् तस्य पुल्लिंगे प्रथमैक वचने सौ रूपं वर्तते अधीयन्। अत्र इण्वद् भावो न विहितः। यदि इण्वद् भावः स्यात् तदा तु इयङं बाधित्वा यण् स्यात्। यनि कृते किं रूपं भवेत् अधीयन्। यथा लटि भवति यन्ति तत्र अधि इति उपसर्गयोगे अधीयन्ति तथा क्षतरि क्षत्रि प्रत्यये पुल्लिंगे प्रथमैक वचने किं रूपं भविष्यति अधीयन्। अधीयन् कस्मिन् पक्षे इण्वद् भाव पक्षे यण् पक्षे। इण्वद् भावस्य अभावे यणः अभावे इयङि कृते रूपं भवति अधीयन्। तो भट्टी काव्यस्य अयं प्रयोगः प्रमाणं वर्तते यत् इण्वद् भावः आर्धधातुकाधिकारोक्त कार्ये एव भवति। अवगतं प्रमाणम् अपि दत्तं। स सीतयो राघवयोरधीयन् श्वसन् कदुष्णं पुरमाविवेश। कदुष्णं श्वसन् उष्णं निःश्वासं त्यजन् पुरीं पुरं पुरीं अयोध्या पुरीं आविवेश प्रविवेश। अवगतः? अग्रे किमस्ति? अग्रे तो धातुः अन्यः वर्तते। अस्यैव धातोः रूपाणि अवशिष्टानि वक्तव्यानि। कस्मिन् लकारे रूपाणि उक्तानि? लङि लकारे। इदानीं विधिलिङि धातुः वर्तते। इ धातुः तस्य रूपाणि इयात् इयाताम् इयुः इयाः इयातम् इयात इयाम् इयाव इयाम। आशीर्लिङि इकारस्य दीर्घे इयात् इयास्ताम् इयासुः इयाः इयास्तम् इयास्त इयासम इयास्व इयास्म। किंच लुङि लकारे इण्वद् भावेन इणो गा लुङि। अत्र तु विकल्पः नास्ति सर्वेषां मतेन वर्तते। इण्वद् भावेन गादेशो भविष्यति। यथा इण् धातोः रूपं तथैव अस्यापि अस्य प्रयोगाः अधिपूर्वकाः कर्तव्याः। विधिलिङि अधियात् अधियाताम् अधियुः अधियाः अधियातम् अधियात अधियाम् अधियाव अधियाम। आशीर्लिङि अधियात् अधियास्ताम् अधियासुः अधियाः अधियास्तम् अधियास्त अधियासम् अधियास्व अधियास्म। लुङि अध्यगात् अध्यगाताम् अध्यगुः अध्यगाः अध्यगातम् अध्यगात अध्यगाम् अध्यगाव अध्यगाम। लृङि लृङि तु स्यो प्रत्यये परे धातोः इकारस्य गुणः भवति एकारः। आडागमो भवति
आटश्च इति वृद्धिर्भवति, ऐष्यत् इति रूपं भवति, तत्र अधि इति उपसर्गयोगे अध्यैष्यत्, अध्यैष्यताम्, अध्यैष्यन्, अध्यैष्यः, अध्यैष्यतम्, अध्यैष्यत, अध्यैष्यम्, अध्यैष्याव, अध्यैष्याम। एतानि सर्वाणि रूपाणि इक् स्मरणे इति धातोः निगदितानि भवतु। अत्रैव पाठविरामः। ओम शान्ति शान्ति शान्तिः।